कदापि स्त्रीलिंगे कथम प्रयोग करणीय नहीं पाठ्य चिंत्य तो महोदय अथवा हम एक बालिका चिंतन भगवंत सभी विधानी स्त्रीलिंग बालिका मम नाम राधा मम नाम राधा भवत्याः नाम किम् मम नाम मीरा भवत्याः नाम किम् भवत्याः नाम किम् मम नाम मीरा भवत्याः नाम किम् मम नाम गंगा भवत्याः नाम किम् मम नाम राधा भवत्याः नाम किम् मम नाम सरस्वती नाम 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 भवत्याः नाम किम् मम नाम गंगा भवत्याः नाम किम् मम नाम भवत्याः नाम सहकाय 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 सहकाय
बिंजा कह बिंजा सह बिंजा सह बिंजा कह बिंजा सह बिंजा सह बिंजा प्रथम वस्तुना नामानि वदामि अतः सोये सह युक्त लिखा जस कह सह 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 जस कह चमस Gracias.
दूरसी कृते इष्टः समीपस्य कृते एषः Yeah.
हस्तः अस्ति, हस्तः अस्ति, हस्तः वा आम हस्तः, हस्तः वा आम हस्तः, हस्तः वा आम हस्तः, कर्णः वा आम कर्णः, नासिका वा आम नासिका, दण्डदीपः वा आम दण्डदीपः, व्यजनं वा आम व्यजनं, उत्पीठिका वा आम उत्पीठिका, आसन्दः वा आम आसन्दः, आम इत्युक्ते Thank you.
Tichatrika. Tichatrika. That's very good. Thank you.
होना एकांत रहते हैं, एक बार कंठस्थ होना तो अत्र सह एक घटे धनम स्थापित
पुनः द्वितीय दिनांक तक गर्भणि गच्छति अधनम् स्वीकृत्य तत्र स्थापयति। पुनः प्रतिदिनं तस्य एकेषा एव कर्म चलति, प्रतिदिनं गच्छति धनं मिलति तदे स्थापयति। पुनः बहुदिनानन्तरं सः घटः पूर्णः भवति, पूर्णधनेन पूर्णः भवति। पुनः एकदा सः चिन्तयति यदि मम पार्श्वे बहुधनं भवत् इदानीम् अहं किं करोमि, भ्रमणार्थं तीर्थयात्रां कर्तुं गच्छामि। सः चिन्तयति कुत्र गच्छामि, सः चिन्तयति ओ काशी अस्ति, काशीनगरी वाराणसी प्रसिद्धतीर्थस्थली अस्ति, अहं तत्र गच्छामि। सः घटमेव भवति, प्राचीनकाले घटमेव अधिकं चलति स्म तस्मिन् समये, यथा इदानीं सूर्यप्लेस् इत्यादिकं तद् न भवति स्म। सः तद् घटं स्वीकृत्य तीर्थयात्रा कर्तुं गच्छति। सः बहु निद्रा दिनानन्तरं तत्र वाराणसीं प्राप्नोति। पुनः वाराणसीं प्राप्य सः पश्यति तत्र शिवमन्दिरमस्ति, काशीविश्वनाथमन्दिरं, पुनः तस्य समीपं गङ्गा प्रवहति। सः चिन्तयति मम बहु श्रान्तः अस्मि, श्रान्तः पुनः मम श्रान्तता भविष्यति। सः चिन्तयति पूर्वम् अहं स्नानं करोमि, अनन्तरं मन्दिरं गच्छामि। सः स्नानं कर्तुं सिद्धः भवति, तथा सः चिन्तयति मम पार्श्वे बहु धनमस्ति, यदि अहं तत्र एवमेव स्थापयामि आगमिष्यति धनं नेष्यति। पुनः सः किं करोति, तत्र बालुका भवति, नदीकिनारे बालुका एव भवति, तद्वर्तते तत्र सः गर्तं खनोति, गर्तं खनति तत्र घटं स्थापयति। तस्य उपरि रेत् बालुका तस्य शिवलिङ्गनिर्माणं करोति, शिवलिङ्गनिर्माणं करोति, अनन्तरं स्नानं कर्तुं गच्छति। शान्तिः प्राप्यते, सः आनन्देन स्नानं करोति, तस्य ध्यानमेव नास्ति यत् मम धनं तत्र अस्ति। स एकः कोऽपि आगच्छति, अहं पश्यति अत्र एकं शिवलिङ्गम् अस्ति, तत्र एकः जनः स्नानं करोति,
को मान